इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। भारत इथियोपिया देशौ परस्परम् 8 सन्धिपत्राणि हस्ताक्षरितवन्तौ। सम्बन्धान् च रणनीतिक सहभागित्वं यावत् अवर्धयताम्। प्रधानमन्त्री नरेन्द्रमोदी अकथयत् यत् वैश्विक दक्षिण क्षेत्रं स्वकीयं भविष्यं स्वयमेव लिखति। प्रधानमन्त्री नरेन्द्रमोदी स्वकीयायाः देशत्रयस्य यात्रायाः अन्तिमचरणे अद्य सायं ओमानदेशस्य मस्कट नगरं प्राप्स्यति। नवदिल्ल्या बांग्लादेशस्य उच्चायुक्तः संसूचितः सहैव प्रतिवेशि देशे निरन्तरम् अधोगतिं प्रति गम्यमानं सुरक्षा वातावरणम् उद्दिश्य गभीरा चिन्ता व्यक्तीकृता। भारतीय चलचित्रं होमबाउण्ड सर्वश्रेष्ठान्तराष्ट्रिय चलचित्र श्रेण्याम् ऑस्कर पुरस्काराय विचितं सञ्जातम्। अपि च भारत दक्षिणाफ्रीका देशयोः मध्ये 20-20 अन्ताराष्ट्रिय स्पर्धा अद्य लखनऊ नगरे सायं 7:30 भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी इथियोपिया देशस्य अदिस अबाबा नगरे संसदः संयुक्त सम्मेलनं सम्बोधितवान्। प्रधानमन्त्री अवदत् यत् भारतम् इथियोपिया इत्येतौ सम्मिल्य विश्वदृष्टिं धारयतः, यत्र ग्लोबल साउथ इत्येतत् कस्यापि विरुद्धं न अपितु सर्वेषां कृते समुद्भवति। सः अवदत् यत् ग्लोबल साउथ इतीदं स्वकीयं भाग्यं लिखति। The global south is writing its own destiny, and India and Ethiopia share a vision for it. Our vision is of a world where the global south rises not against anyone but for everyone. श्री मोदी अवदत् यत् भारतम् इथियोपिया च क्षेत्रीय शान्त्यै सुरक्षायै च स्वाभाविक सहभागिनौ स्तः, अपि च लोकतन्त्रं तयोः जीवनमार्गमस्ति। ततः परं प्रधानमन्त्री स्वकीयायाः त्रिराष्ट्र यात्रायाः अन्तिमचरणे ओमानदेशं प्रति प्रस्थितवान्। अफ्रीका देशस्य 2 दिवसीय यात्रायां प्रधानमन्त्री नरेन्द्रमोदी अदिस अबाबा नगरे इथियोपिया देशस्य समकक्षीयेन अबी अहमद अली इत्यनेन सह विस्तृतं वार्तालापम् अकरोत्। भारत इथियोपिया देशयोः ऐतिहासिक सम्बन्धाः सामरिक सहभागित्वरूपेण वर्धितवन्तः सन्ति। उभयदेशौ 8 संख्याकेषु MOU इत्येतेषु अपि हस्ताक्षराणि कृतवन्तौ, येषु स्ट्रेटेजिक पार्टनरशिप इत्यस्मिन् सम्बन्धानाम् उन्नतीकरणम् अपि अन्तर्भवति। भारत इथियोपिया सहभागित्वस्य सुदृढीकरणाय तस्य योगदानस्य कृते वैश्विक राजनीतिज्ञरूपेण तस्य दूरदर्शी नेतृत्वस्य च कृते प्रधानमन्त्रिणे नरेन्द्रमोदिने इथियोपिया देशस्य सर्वोच्च पुरस्कारं द ग्रेट ऑनर निशान ऑफ इथियोपिया इत्येतत् सम्मानम् इथियोपिया देशस्य प्रधानमन्त्रिणा प्रदत्तम्। प्रधानमन्त्री नरेन्द्रमोदी जॉर्डन इथियोपिया देशयोः यात्रां समाप्य अनन्तरं राष्ट्रत्रयस्य यात्रायाः अन्तिमे चरणे अद्य सायं ओमान देशस्य राजधानी मस्कट नगरं प्राप्तवान्। ओमान राष्ट्रस्य राज्यप्रमुखस्य सुल्तान हैथम बिन तारिक इत्यस्य आमन्त्रणेन प्रधानमन्त्री ओमान देशं समागच्छत्। प्रधानमन्त्रिणः यात्राविषयिकीं सूचनां प्रदातुम् अस्माकं संवाददाता मस्कट नगरे ओमान देशस्य भारतीय राजदूतेन GV श्रीनिवासेन सह वार्तालापम् अकरोत्। श्रीनिवासः अवदत् यत् उभयदेशौ आतंकवादस्य सर्वविधरूपाणां निन्दां कुर्वन्तौ एतत् विरुद्धं युद्धं कर्तुं च परस्परं संकल्पितौ स्तः। सामरिक दृष्ट्या अपि उभौ परस्परं अतीव महत्वपूर्णौ स्तः। भारतम् अद्य भारते बांग्लादेशस्य उच्चायुक्तं रियाज हमीदुल्ला इत्येतम् आहूय बांग्लादेशे सतत पतनशीलस्य सुरक्षा वातावरणस्य विषये भारतस्य प्रबलचिन्तां प्रकटितवान्। एकस्मिन् वक्तव्ये विदेशमन्त्रालयः अवदत् यत् बांग्लादेशस्य उच्चायुक्ताय केषाञ्चित् अतिवादिनां तत्त्वानां कुकृत्यानि संसूचितानि, ये ढाका नगरे भारतीय मिशन इत्येतत् विरुध्य सुरक्षा व्यवस्थां निर्मातुं योजनां घोषयन्ति स्म। सः स्पष्टीकृतवान् यत् बांग्लादेशे सद्य एव घटितानां घटनानां विषये अतिवादिभिः तत्त्वैः कल्पितं मिथ्या विवरणं भारतं पूर्णतया निराकरोति। मन्त्रालयः एतादृशीं परिस्थितिं दुर्भाग्यपूर्णाम् इति अमन्यत। अपि च अन्तरिम सर्वकारेण समग्रान्वेषणं न कृतम् अस्ति, न च घटनानां विषये भारतेन सह सार्थक साक्ष्यानाम् आदानं प्रदानं च कृतमस्ति।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारत परिवर्तनार्थं परमाणुर्जायाः सुस्थिर उपयोगः तथा प्रगतिविधेयकं 2025 इत्येतत् लोकसभायां चर्चितुम् अङ्गीकर्तुं च स्वीकृतमस्ति। देशवासिनां कल्याणार्थं परमाणु ऊर्जायाः आयनीकरण विकिरणस्य च विकासः अस्य विधेयकस्य लक्ष्यमस्ति। अस्य सुरक्षितोपायोगाय सुदृढ विनियामक संरचना अपि प्रदातुं प्रयतते। विधेयकं परमाणुर्जा विनियामक मण्डलस्य परमाणु ऊर्जा निवारण परामर्श परिषदः च स्थापनं कर्तुं प्रयतते। विधेयकम् उपस्थापयन् परमाणु ऊर्जा राज्यमन्त्री डॉ जितेन्द्र सिंह वर्यः अवदत् यत् सम्पूर्णं विश्वं स्वच्छोर्जां प्रति गच्छत् अस्ति तथा च सर्वकारेण 47-200 100 गीगावाट् परिमितस्य परमाणुर्जा क्षमतां प्राप्तुं लक्ष्यं निर्धारितमस्ति। धीरज घैवन इत्यनेन निर्देशितं होम बॉन्ड इति भारतीय चलच्चित्रं सर्वश्रेष्ठ अन्ताराष्ट्रिय चलच्चित्रम् इत्यस्मिन् वर्गे 98तमाय ऑस्कर इति पुरस्काराय चितमस्ति। जयशंकरः अद्य भूटानदेशस्य विदेशमन्त्रिणे लियोन्पो DN धुंगेल इत्यस्मै भूटानदेशस्य जनानां च कृते राष्ट्रियदिवसस्य ग्योलोंग दुचेन इत्यस्य शुभाशयाः प्रेषितवान्। सामाजिक संदेश माध्यमेन डॉ जयशंकरः अवदत् यत् भारतं द्वयोः देशयोः मध्ये विशिष्टम् अद्वितीयं च सहभागित्वं निरन्तरं विकसितुं प्रतिबद्धमस्ति। राष्ट्रपति द्रौपदी मुर्मुवर्या अद्य अपराह्ने हैदराबाद नगरस्य हंकिम्पेट विमानस्थानकं प्राप्तवती। राष्ट्रपतिवर्या आन्ध्रप्रदेशस्य तिरुपति नगरात् वार्षिक दक्षिण प्रवासं समागत्य सिकन्दराबाद जनपदस्य बोलरम नगरस्य राष्ट्रपति निलयं प्रति प्रस्थितवती। राष्ट्रपति कार्यालयः 6 दिनानि यावत् राष्ट्रपति निलयम् इत्यस्मात् अस्य मासस्य 22 दिनाङ्कपर्यन्तं कार्यं करिष्यति। राष्ट्रपतिवर्या अस्मिन् मासे 19 दिनाङ्के राज्य लोकसेवा आयोगानाम् अध्यक्षाणां राष्ट्रिय सम्मेलनस्य उद्घाटनमपि करिष्यति। सहैव अस्य मासस्य 20 दिनाङ्के गच्चिबौली नगरे ब्रह्मकुमारी जनैः आयोजिते भारतस्य कालातीतज्ञानं शान्ति प्रगत्योः प्रशस्तमार्गम् इत्यस्मिन् विषये सम्मेलने भागं ग्रहीष्यति। तेलंगाना राज्यस्य राज्यपालः जिष्णुदेव वर्मा, उपमुख्यमन्त्री भट्टी विक्रमार्कः, भविष्यमाणः मन्त्री अनसूया सीतक्का, राज्यस्य मुख्यसचिवः के रामकृष्णराव, डीजीपी शिवधर रेड्डी च विमानस्थानके राष्ट्रपति वर्यायाः स्वागतम् अकुर्वन्। सशस्त्रसेनायाः अनेके वरिष्ठाधिकारिणः अपि तत्र उपस्थिताः आसन्। भारतस्य हस्तशिल्पस्य वस्त्राणां च निर्याते गतवर्षस्य समानमासस्य अपेक्षया अस्मिन् वर्षे नवम्बर मासे 9.4% मितस्य वृद्धिः सञ्जाता। केन्द्र सर्वकारः अवदत् यत् अद्य पर्यन्तं भारतीय विशिष्ट परिचय प्राधिकरणस्य UADIA इत्यस्य डेटाबेस इत्यस्मात् आधार कार्ड धारकाणां दत्तांश नियमानां किमपि उल्लङ्घनं न अभवत्। सूचना प्रौद्योगिकी इत्यस्य विभागस्य राज्यमन्त्री जितिन प्रसादः अद्य लोकसभायाम् एकस्य प्रश्नस्य लिखिते प्रत्युत्तरे एतत् संसूचितवान्। सः अवदत् यत् आधारः विश्वस्य बृहत्तमा बायोमेट्रिक परिचय व्यवस्था अस्ति यत्र प्रायः 34,100 कोटि जनाः जीवन्तः आधारधारकाः सन्ति। श्रीप्रसादः समसूचयत् यत् आधारमाध्यमेन 16,000 कोटि रूप्यकाणां प्रमाणनं सम्पन्नं जातमस्ति। भारत अर्जेंटीना देशयोः मध्ये द्वैपाक्षिक कृषि अनुसंधान प्रौद्योगिक्याः आदान प्रदानाय अद्य नवदिल्ल्यां वर्षत्रयस्य कार्ययोजनायां हस्ताक्षरं सञ्जातम्। भारतीय कृषि अनुसंधान परिषदः अपि च अर्जेंटीना देशस्य राष्ट्रिय कृषि तन्त्रज्ञान संस्थानस्य मध्ये हस्ताक्षरिता एषा कार्ययोजना प्राकृतिक संसाधन प्रबन्धनं, शून्य कृषिः, यान्त्रिकीकरणं, सूक्ष्म सिंचनम्, उर्वरकं चेत्यादीनां सुस्थिर कृषि विज्ञान क्षेत्रे सहयोगं स्थापयिष्यति। पुरुष क्रिकेट स्पर्धायां भारत दक्षिणाफ्रिका देशयोः मध्ये 20-20 अन्ताराष्ट्रिय स्पर्धा अद्य लखनऊ-नगरे सायं 7:30 भारतरत्न श्री अटल बिहारी वाजपेयी एकानाम् अन्ताराष्ट्रिय क्रिकेट क्रीडाङ्गणे भविष्यति इति वार्ताः।